पृथिविनो भवानक्षरा निवेशने चक्राणः कर्मसप्रथाः। ओंकारं भूम्यै नमः, कमलासनाय नमः, आधारशक्ति नमः, भूम्यै नमः। पञ्चोपचार सम्पूज्य नमस्कारं करोमि। पृथ्वी त्वया धृता लोकां, देवी त्वं विष्णुना धृतां। त्वं धारय देवी पवित्रं कुरु चासर। करं भूयितां नमः। वरुणपूजनम् अहं दक्षिणस्ते नक्षत्रपुष्पं गृहीत्वा ॐ तद्वायाभि ब्रह्मणा बन्धमानसदासासे यजमानो हरिभिः हरिरमानो वरुणे अमोदर्शगुं समान आयो प्रमोकिः। अपां पदेवं वरुणाय नमः। ॐ ऋग्वेदाय नमः, यजुर्वेदाय नमः, सामवेदाय नमः, अथर्ववेदाय नमः। गन्धादि सम्पूज्य नमस्कारं करोमि। गङ्गे से यमुने सेवा गोदावरी सरस्वती। नर्मदे सिन्धु कावेरी जलस्मिन् कुरु। ॐ आपो इष्टा भयो भुवता न ऊर्जे ददातनः महेरणाय चले यो वः शिवतमो रसतुलभाजयते हरः उदतेरिव मातरः तस्मा अरण्यमामो यशजाय जिन्वत आपो जनयथा जनः। पूज्यः वरुणदेवता पूजनं प्रियन्त।